सबसे पहले 3 बार ओम मंत्र का उच्चारण, फिर 25वें संपुट से प्रारंभ। ओम। देवानां त्रिगुणजनितानामपि शिरे त्रयाणा देवानां त्रिगुणजनितानामपि शिरे भवेत् पूजा पूजा तव चरणयोर्या विरचिता। भवेत् पूजा पूजा तव चरणयो या विरचिता। तथा हि त्वत्पादो वहनमणिपीठस्य निकटे। तथा हि त्वत्पादो वहनमणिपीठस्य निकटे। स्थिता ये ते शश्वन् मुकुलितकरोत्तं समुकुता। स्थिता ते शश्वन् मुकुलितकरोत्तं समुकुटा। शिव शक्त्या युक्तो यदि भवति शक्तः प्रभवितुम्। शिव शक्त्या युक्तो यदि भवति शक्तः प्रभवितुम्। न चेदेवं देवो न खलु कुशलस्पन्दितुमपि। न चेदेवं देवो न खलु कुशलस्पन्दितुमपि। अतस्त्वामाराध्या हरिहर विरिञ्च्यादिभिरपि। अतस्त्वामाराध्या हरिहर विरिञ्च्यादिभिरपि। प्रणन्तुं स्तोतुं वा कथमकृतपुण्या प्रभवति। प्रणन्तु स्तोतुं वा कथमकृतपुण्या प्रभवति। तनीयां सम्पांसुं तव चरणपङ्केरुहभवम्। तनीयां सम्पांसु तव चरणपङ्केरुहभवम्। विरिञ्चि संचिन्वन् विरचयति लोकान् विकलम्। विरिञ्चि संचिन्वन् विरचयति लोकान् विकलम्। वहत्येनं शौरी कथमपि सहस्रेण शिरसा। वहत्येनं शौरी कथमपि सहस्रेण शिरसा। हर संक्षोद्यनं भजति भसितोद्धूलनविधिम्। हर संक्षुधेनं भजति भसितोद्धूलनविधिम्। अविद्यानामन्तः। तिमिरमिहिरोद्दीपनकरी जडाना चैतन्या स्तबकमकरन्दश्रुतिझरी दरिद्राणा चिन्ता मणिगुणनिका जन्मजलधो निमग्नानां दृष्ट्वा मुरारिपुवराहस्य भवन्ति तदन्यपाणिभ्यामभयवरदो देवतगणा त्वमेका नैवासि प्रकटितवराभीतभिनया भयात्रासुदातु फलमपि च वाञ्छा समधिकम् शरण्ये लोकानां तव हि चरणावेव निपुणो हरित्वास्माद्य प्रणतजनसौभाग्यजननी पुरा नारी भूत्वा पुररिपुमपि क्षोभमय स्वरं पीत्वा नत्वा रतिनयनलेह्यवपुषा मुनीनामप्यन्त्या प्रभवति मोहाय महताम् अनुपश्यो मोर्म्या मधुकरमिलीक्षं च विशिखा वसन्त सामन्तो मलय मरुदायो धनरथ तथाप्येकः सर्वं हिमगिरिसुते कामपि कृपान् अपाङ्गाये लब्धा जगदिदमनो विजयते प्रणत्वा चिदामा करिकलभकुम्भस्तनभरा परिक्षीणा मध्ये परिगणशरश्चन्द्रवदना धनुर्बाणं पाशा शृणिमपि दधाना करतले पुरस्तादासां पुरशिका सुधा सिन्धुर्मध्ये सुरभितपिवाकी परिवृते मणिद्वीपे नीपो पवनवति चिन्तामणिगृहे शिवाकारे मध्ये परमशिवपर्यङ्कनिलया भजन्ति त्वा धन्या कतिचन चिदानन्दलहरी नहि मूलाधारे कमपि मणिपूरे हुतवहं स्थितं स्वाधिष्ठाने हृदि मरुतमाकाशमुपरि मनोऽपि भ्रूमध्ये सकलमपि भित्त्वा कुलपथं सहस्रारे पद्मे सहरहसि पत्वा विहरसे सुधाधारासारे शरणयुगलान्तर्विगलिते प्रपञ्चं सिञ्चन्ति पुनरपि रसानाय अवाप्य स्वाभूर्मि भुजगनिभमद्युष्टवलयं स्वमातानं कृत्वा स्वभिषितमनां। शशिकुलकुण्डे कुहरिणी चतुर्भिः श्रीकण्ठे शिवयुवतिः पञ्चभिरपि प्रवृद्धाभिः शम्भो नवनिरसिमूला प्रकृतिः त्रयश्चत्वारि सा वसुधलकलाश्वत्रिवलया त्रिरेखाभिः सार्धं तव चरणकोणापरिणतां त्वदीयं सौन्दर्यं तुहिनगिरिकन्ये तुलयितुं कविन्दा कल्पते कथमपि विरिञ्चि प्रभृतः यदा लोक्य स्तुत्या अमरललनायाति मनसा तपोभिर्दुष्प्रामा मतिगिरिशसायोजपदवीं नरे वर्षीयासं नयनविरसं नर्मसुजड तवापङ्गलने पतितमनुधावन्ति शतशः गणदेवी बद्ध्वा कुशकलशविस्रस्तसिजया हठाद्यूटोऽध्यांस्यो विगलितदुगुळायुवतया शिवं षट्पञ्चाशत् विश्वमधिकपञ्चाशदुदके हुताशे चतुरधिकपञ्चाशदनिले दिवि तिष्ठत्रिंशं मनसि च चतुष्षष्टिरिति मयूखास्तेषामपि उपरि तव पादाम्बुजयुगं शरज्योत्स्नाशुभ्रां शशियुतजटाजूटमुकुटां सरस्त्रासत्रास स्थगितगुटिका पुस्तककरां सत्वेन्द्रं त्वां नत्वा कथमिव सदा सन्निबधते मधुक्षीणद्राक्षा मधुरि मधुरीणाभणितया कविद्राणां चेता कमलवनवालातपरुचिं भजन्ते ये सन्तः कविचिदरुणामेव भवति विरिञ्चि प्रेयसा स्तरलतरुशृङ्गारलहरी गभीराभिर्मध्ये विदधति स्वभारजननी सवित्रीभिर्वाचा शशिमणिशिलाभङ्गरुचिभिः वशिन्याध्याभिस्त्वा सह जननि सञ्चिन्तयति सकर्ता काव्यानां भवति सहता भङ्गिसुभगे अचोभिर्वाग्देवी वदनमलयामोदमधुरे तनुसायाभिस्ते तरुणधरणीशेषरणिभिः दिवं सर्वामूर्वी अरुणिमणिमग्ना स्मरति या भवन्त्यसग्रस्य। वनहरिणशालीननयना सहो वश्या वश्या कति कति न गीर्वाणरणिका मुखविन्दुकृता कुचयुगमधस्तस्य तदयो हकारार्धं ध्याये धरमहिषिते मन्मथकला ससद्य संक्षोभं नयति वलिनायिष्यति लघु त्रिलोकीमप्यासु भ्रमयति समिन्दुस्तनयुगाम् किरन्दीमङ्गेभ्यः किरणनिकुरुम्बामृतरसं विदितामधत्ते हिमकरशिलामूर्तिनिवय ससर्पाणां शमयति शकुन्ताधिपैव ज्वरपुष्टां दृष्ट्वा सुखयति सुधासारशिरया तटिलेखातन्वी तपन शशिशेषानरमयी विषण्णावन्यामपि उपरि कमलानां तव कलां महापद्मातव्या मुलिमफलमायेण मनसा महान्तपश्यन्तो दधति परमाह्लादवहरी भवानी त्वं दासी मयि वितरदृष्टि सकरुणा इति श्रोतुवाञ्छन् कथयति भवानी त्वमितया तदेवं त्वं तस्मै दिशसि निजसायुजपदवीं मुकुन्द ब्रह्मेन्द्र स्फुटमुकुटनीराजितपदा त्वया नृत्यं वामं वपुपरमेष्टेन मनसा शरीरार्धं शम्भो रपरमतिशंसैर्हृतमभू तथा हि त्वद्रूपं सकलमरुणाभं त्रिनयनं कुचाभ्यामाननं कुटिलशिशिचूडालमुकुटं जगत्सुस्ते धाता हरिरवति रुद्र क्षपयते तिरस्कुर्वन्नेष स्वमपि वपुरीशस्तिरति सदा पूर्व सर्वं तदिदमनुगृह्णाति शिव तवाज्ञानालब्धा क्षणचलित त्रयाणा देवानां त्रिगुणजनितानां शिवे भवे पूजा पूजा तव चरणयो या विरचिता यथा हितोपादो वहनमणिपीठस्य निकटे स्थिता एते स्वस्वं मुकुलितकरोतं समुकुटा विरञ्चि पञ्चत्वं व्रजति हरिणात्मति विरति विनाशं कीनाशो। भजति धनदो याति विधनं विचन्द्रा माहेन्द्री विपतिरपि सम्मीलति दृशा मोहासंहारेऽस्मिन् विरहति सति स्वपतिरसो जपो जल्पा शिल्पं सकलमपि मुद्रा विरचनं गति प्रदक्षिणं भ्रमणमशनाद्या बुद्धिविधि प्रणाम सर्वेषां सुखमखिलमात्मा प्रणदृष्ट्वा सपर्यापर्याय स्तव भवतु यन्मे विलसियं ददाने दीनेभ्यः श्रियमनिशमाशानुसदृशी अनन्तं सौन्दर्यं प्रकरमकरन्द विकिरति तवास्मिन्मन्दार स्तवकसुभगे यातु चरणे निमज्जन्मज्जीव कारणचरणे चरणता सुधावाप्यास्माद्य प्रतिभयजरा मृत्युहरिणी विपाद्यन्ते विश्वे विदिशतमखाद्यादिविशदा करालं यच्छेलं कबलितवत कालकलना न शम्भोस्तं मूलं जननि तव तातङ्कमहिमा किरीटं वैरिण्वं परिहर पुरकेटभविदा कठोरे कोटीरे स्पर्शसि जाहि संहारि मकुटं प्रणम्ये केषु प्रसवमुपयातस्य भवनं भवस्याव्युत्थाने तव परिजनोक्तिर्विजयते चतुष्षष्ट्यातन्त्रे सकलमभिसन्धाय भुवनं स्थितस्तत्सिद्धि प्रसभपरतन्त्रे पशुपति पुनस्त्वन्निर्बन्धा पुरुषार्थैकघटना स्वतन्त्रं ते तन्त्रं क्षितितलवाकीतरहितं शिवशक्तिकामा क्षितिरथरविशीतकिरणं स्मरोऽहं संशक्र चरमुचरामाय हरय अमीर्लेखाभिः तिसृभिरवसानेषु घटिता भजन्ते वर्णास्ते तव जननि नामावयवतां स्मरं योनि लक्ष्मी त्रितयमिदमाद्ये तव मनः निधायैके नित्ये निरवधि ममाहो रसिता जपन्ति त्वां चिन्ता मणिगुणनिभद्याशवलया शिवात्मजुग्मन्त सुरभिघृतधाराभुतिशते शरीरं त्वशम्भो शशिमिहिरवक्षोरुहयुगं तवात्मानं मन्ये भगवति नवात्मानमनधम् अतः शेषशेषी त्वयमुभयसाधारणतया स्थितः सम्बोधो वा समरसपरानन्दपरस्त्वं व्योमस्त्वं मरुदसि मरुसारस्थिरसि स्वमापस्त्वं भूमि स्त्वयि परिगणायां नहि परं त्वमेव स्वात्मानं परिणमयितु विश्ववपुषा चिदानन्दाकारं हरमहर्षिभावेन बिभृशे तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भुं वन्दे परिमिलितपार्श्वं परचिता यमाराध्यं भक्त्या रविशशिशुचीनामविषये निरालोके लोके निवसति बालोकभवने विशुद्धौ ते शुद्ध स्फटिकविशदं व्योमजनकं शिवं सेवे देवी मपि शिवसमानाव्यसनिं ययो कान्त्या शान्त्या शशिकिरणसारूप्यसरणिं विभुकान्तस्वान्ता विलसति चकोरीव जगति समुलीलसंवित् कमलमकरन्दे करसिकं भजेऽहं सद्वन्द्वं किमपि महतां मानसचरं यदालापादष्टा दशगुणितविद्या परिणति यदा दत्ते दोषात् गुणमखिलमध्यापयैव तव स्वाधिष्ठाने कृतवहमधिष्ठाय निरतं तमीले संवर्तं जननि महतीं च समयां यदा लोके लोकान् दहति महती क्रोधकलिले दयाद्राया दृष्टिः शिशिरमुपचारं रचयति तटीस्वन्तं शक्त्या तिमिरपरिवृत्ते स्फुरणया स्फुरन्नानारत्ना भरणपरिणद्धेन्द्रधनुषं तव श्यामं मेघं कमपि मणिपूरे कशरणं निषेवे वर्षन्तं हरमिहिरतं त्रिभुवनं तवाधारे मूले सहसमयलास्य परया नवात्मानं वन्दे नवरसमहाताण्डवनटं उभाभ्यामेताभ्यां मुदय विधिमुद्दिश्य दयया सनाथाभ्यां जज्ञे जनकजननीमज्जगदिदं गतेर्माणिक्यत्वं गगनमणिभिः सान्द्रघटितम्। किरीटं ते हेमं हिमगिरिसुते कीर्तयति या समीरे छाया चूर्णशबलं चन्द्रशकलं धनुषनाशिरं किमिदमिति बध्नाति धिषणां धुनोतु ध्यानं न स्फुरतदलितेन्दीवरवनम् घनं स्निग्धं स्वच्छं चिकुरनिकुरं तव शिवे यदीयं सौरभ्यं सहजमुपलब्धुं सुमनसा वसन्त्यस्मिन् मन्ये बलमथनवाति वितपिनां वहन्ति सिन्दूरं प्रबलकबरी भारतिमिरा निशां वृन्दैर्वन्दे कृतमिव नवीनार्ककिरणं तनोतु क्षेमं तव वदन सौन्दर्यलहरी परिवाहस्रोतः सरणिरिव सीमान्तसरणि अरण्ये स्वाभाव्या दालिकुलहसश्रीभिरलकै हरितं ते वक्त्रं परिहसति पङ्केरुहरुचिं परस्वेयस्मै दशनरुचिकिञ्जकरुचिरे सुगन्धौ माद्यन्ति स्मरमथन चक्षुर्मधुलिहा ललाटं लावण्यं द्युतिविमलमाभाति तव या द्वितीयं तन्मये मुकुटखटितं चन्द्रशकलं विपर्यासन्यासा उभयकृतसन्धानमयिता सुधालेपस्फूर्तिः परिणमति रासाहिमकरा युवौ भुग्ने किञ्चित् दमनभयभङ्गव्यसनिनी त्वदीये नेत्राभ्यां मधुकररुचिभ्यां हृदगुणे धनुर्मन्ये संये तरकरगृहीतं रतिपते प्रकोष्ठे मुष्टौ च स्थगयति निगूढान्तरमुने अहं सुते साव्यं तव नयनमर्कात्मकतया क्रियामां ते सृजति रजनीनायकममुं तृतीया दृष्टिस्ते धरदलितहेमाम्बुजरुचि समाघते सन्ध्या दिवसनिशयोरन्तरचरी विशाला कल्याणी स्फुटरुचिरयोध्या कुवलये कृपाधारा धारा किमपि मधुरा भोगवतिका अवन्ति दृष्टिस्ते बहुनगरविस्तारविजया ध्रुवं सत्तन्नाम व्यवहरणयोग्या विजयते। श्रयते कवीनां सन्दर्भ समकमकरन्दे कभरितं कटाक्षव्याक्षेप भ्रमरकलभकर्णयुगलम् अमुञ्चन्तो दृष्ट्वा तव नवरसास्वादकरणो असूया संसर्गा दलितनयनं किञ्चिदरुणं शिवे शृङ्गारार्द्रा तदितरमुखे कुत्सनपरा सरोषा गङ्गायां गिरिशयने विस्मयवती हराहिभ्यो भीता सरसिरुह सौभाग्यजननी सखीषु स्मेराते मयि जयति दृष्टि सकरुणा गते कर्णाभ्यर्णं गरुतैव पक्षाणि दधति पुरां हेतुश्चित्ता रसमरसविद्रावणफले इमे नेत्रे गोत्रा धरपतिकुलोत्संसकलिके तव कर्णाकृष्ण स्मरशरविलासौ कलयत विभक्तत्रैवण्यं व्यतिकरितनीलाम्बुजतया विभाति स्वन्नेत्र त्रितयमिदमीशानदयिते पुनश्चुं देवा गृहिणरुणधवलश्यामरुचिभिः नरसोनो गङ्गा अपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि संभेदमनघे तवापर्णे कर्णे जपनयनशून्यचकिता निलीयन्ते तोये नियतमनिमेषाशफरिता इयं च श्रीर्बद्धा छदपदकवाटं कुवलयं जहाति प्रत्यूषे निशि च विघटय्य प्रविशति निवेशो मे साध्यां प्रलयमुदयं याति जगति तवेत्याहुः सन्तो धरणिधरराजन्यतनये त्वदुन्मेषा जातं जगदिदमशेषं प्रलयत परित्रासुं शङ्के परिहृतनिमेषा सवदृशा वृषाद्राणीयस्या दरदलितनीलोत्पलरुचा धवीयां संवीनं स्थापय कृपया मामपि शिवे अनेनायं धन्यो भवति न च ते हानिर्यता वने वाहन्ये वा समकरनिपातो किमकर अराळं ते पालि जुगलमगराजन्यतनये न केशामाधत्ते कुसुमशरकोदण्डकुतुकम् शिरश्चिनो यत्र श्रवणपथमुल्लङ्घयति। अपाङ्गव्यासङ्गो दिशति शरसन्धानधिषणां स्फुरद्गण्डाभोगा प्रतिफलितताटङ्कयुगलं चतुश्चक्रं मन्ये तव सुखमिदं मन्मथरथं यमारुह्य द्रुह्यं त्वमनिरथमर्केन्दुचरणं महावीरो मारो प्रमथपदये साजितवते सरस्वत्या सूक्ति रमृतलहरी कोशलहरी पिबन्त्या सर्वाणि श्रवणचुलुकाभ्यामविरलं चमत्कारश्लाघा चलितशिरसा कुण्डलगणो झणद्वारे प्रतिवचनाचष्टैवते असौ नासावश गिरिवंशध्वजपटी त्वदीयो नेदीया हरतु कलमस्माकमुचितं महद्यन्नर्मुता शिशिरतरनिःश्वासघटिता समृद्ध्यायास्तासां बहिरपि च मुक्ता मणिधरा प्रकृत्या रक्त्याया स्तव सुदतिदन्तच्छदरुचे प्रवक्ष्ये सादृश्यं जनयतु फलं विद्रुमलया त्वबिम्बं दृग्बिम्बा प्रतिफलनरागादरुणितं तुलामध्यारोढुं कथमिव न लज्जेत कलया स्मितज्योत्स्नाजालं तव वदनचन्द्रस्य पिबतां चकोराणामासि गतिरसतया च जडिमा अतस्ते शीतांशो अमृतलहरीमल्लरुचया पिबन्ति स्वच्छन्दं निशि निशि काञ्जिकधिया अविश्रान्तं मृत्यु गुणगणकथाम्रेण जडा जपा पुण्यच्छाया तव जननि जिह्वा जयति सा यदग्रासीनाया स्फटिकदृशदच्छविनयी सरस्वत्या मूर्ति परिणमति माणिक्यवपुषा रणे जित्वा दैत्वा नयहृतशिरस्त्रे कवचिभिः निवृत्तश्चण्डांश त्रिपुरहर निर्माल्य विमुखे विरिञ्चेन्द्रोपेन्द्रे शशिशिशिरकर्पूरधवला विलिप्यन्ते माता स्तव वदनमूलशकला विपञ्चागायन्ति विविधमपदानं पशुपते त्वया रद्धे वक्तु स्वलितवचसा साधुवचने तदीये माधुर्ये अपलपिततन्त्री कलरवां। निजां वीणावाणी विजुलयति चूलेन विभृतं कराग्रेण स्पृशां तुहिनगिरिणावास्य लतया गिरीशेनोदस्तं मुहुरधरमाना कुलतया कराग्राह्यं शम्भो मुखमुरुरवृन्तं गिरिसुते कथं कारं ब्रूमा स्तव चिरुकमोपम्यरहितं भुजाश्लेषानित्यं पुरदमयितु कान्तकवती तव ग्रीवाधत्ते मुखकमलनालश्रियमियं सतश्वेतकाला वरुबहुलजम्बालमलिना मृगालीलायितं वहति यदहो हारललिता रेखास्तिस्रो गतिगमकगीतैकनिपुणे विवाहव्यानथ त्रिगुणगुणसङ्ख्या प्रतिभुवा विराजन्ते नाना विधमधुररागाकरभुवा त्रयाणां ग्रामाणां स्थितनियमसीमानैव ते मृणालीमूर्तिना तव भुजलतानां चतसृणां चतुर्भिः सौन्दर्यं सरसिज भवस्वति वदने नखेभ्य सन्त्रस्यं प्रथमदमनादन्धकरिको चतुर्णां वक्त्राणां सममभयहस्तार्पणधिया नखानामुद्योते नवनलिनरागं विहसतां कराणां ते कान्तिं कथय कथयाम कथमुखे कयाचिद्वा साम्यं भजतु विधया हस्तकमलं यदि क्रीडलक्ष्मी चरणतललाक्षारुणदलं समं देवी स्कन्द द्विपवदनपीतं स्तनयुगं तवेदं न खेदं हरतु सततं प्रस्तुतमुखं यदा लोक्याशङ्का कुलितहृदयो हासजनकः स्वकुम्भौ हेरम्बः परिमृशति हस्तेन झटिति अमूर्ते वक्षोजा अमृतरसमाणिक्यकुतुको न सन्देहस्पन्दो नगपतिपताके मनसि न पिबन्तौ तौ यस्मात् वेदितवधुसङ्गमरसौ कुमारावतापि विरतवदनक्रोञ्चदमनौ महत्यम्बस्तम्भे रमतनुजकुम्भ प्रकृतिभिः समारब्धा मुक्ता मणिभिरमलां हारलतिकां कुचाभोगो बिम्बा धर। रुचिमिरन्ता सबलितां प्रतापव्यामिश्रा पुरविजयिना कीर्तिमिवते तवास्त्वान्यं नाये तुहिनगिरिकन्ये हृदयता पया पारावार परिवहति सारस्वतैव दयावत्या दत्ता द्रविडशिशुरास्वाद्यतवया कवीनां प्रौढानाम् अजनितकनीया कवयिता हर क्रोधज्वाला बलिभिरबलिरेण वपुषा गभीरे तेनाभि सरसि कृतसङ्गो मनसि जान समुस्तस्थो तस्मात् गजलतनये धूमलतिका जनस्तां जानीते तव जननि रोमावलिरिति यदेन कालिन्दी तनुतरतरङ्गाकृति शिवे विषे मध्ये किञ्चित् जननि तव तद्भाति सुधियां विमर्दाधन्योन्यं कुचकलशयोरन्तरगतं तनुभूतं व्योमा प्रविशति वनाभिः कुहरिणी स्थिरो गङ्गावर्ता स्तनमुकुलरोमावलिलता निजाहारं कुण्डं कुसुमशरतेजो भूतभुजा रते लीलागारं किमपि तव नाभिं गिरिसुते बिलद्वारं सिद्धे गिरिशनयनानां विजयते निसर्गक्षीणस्य स्तनतटभरेण प्लवजुषो नमस्ते नाभौ वरिशुशनकस्फुट्यतैव स्थिरं ते मध्यस्य त्रुटिततटिनीतीरतरुणां समावस्थस्तेनो भवतु कुशलं शैलतनये कुजौ साध्यस्विद्या तथघटितकूर्मासविदुरोः कसन्तो दोर्मूले कनककलशाभौ कलयता तव त्राचुम्भङ्गा गौरवलग्नं तनुभुवा त्रिधानन्दं देवी त्रिवलिलवलिवलिभिरिव गुरुतं विस्तारं क्षितिधरपति पार्वती निजां घृतं वाताच्छिद्य त्वयि हरणरूपेण निदधे अतस्ते विस्तीर्णा गुरुरयमशेषां वसुमतीं हितं वक्राधारः स्थगयति लघुत्वं नयति च हरिद्राणां शून्यां कनककदलीकाण्डपटलीं उभाभ्यामूरुभ्यां। राम उभयमपि निर्जित्य भवति। सुवृत्ताभ्यां पत्युः प्राणिकठिनाभ्यां गिरिसुते विजिज्ञे जानुभ्यां विबुधगरिकुम्भद्वयमपि पराजेतुं रुद्रं द्विगुणशरगर्भौ गिरिसुते निषङ्गौ जङ्घे ते विषमविषितो भारमकृता यदग्रे लक्ष्यते दशशरफलापादयुगली नखाग्रच्छज्ञानः सुरमकुटशाणोधनिशिता श्रुतीनामूर्धानो दधति तव योषेखरतया मयाप्येतौ मातः शिरसि दयया देहि चरणौ ययो पादं पाथ पशुपतिजटाजूटतटिनी ययो राध्या लक्ष्मी अरुणहरिचूडामणिरुचि नमो वाक्यं ब्रूमो नयनरमणीया पदयो तवास्मे द्वन्द्वाय स्फुटरुचिरसालक्तकवते असूयत्यत्यन्तं यदभिहरणाय स्पृहयते पशूनामीशानः प्रमदवनकङ्केलितरवे मृषा कृत्वा गोत्र स्खलनमथ वैलक्षणमिदं ललाटे भर्तारं चरणकमले तालयति ते चिरादन्तशाल्यं दहनकृतमुन्मीलितवता तुलाकोटिर्वाणे किलिकिलितमीशानरिपुणा हिमानि हन्तव्यं हिमगिरिलताक्रान्तिचतुरो निशायां निद्राणं निशि च परभागे च विशदौ परं लक्ष्मीपात्रं श्रियमधिसृजन्नो समयितां सरोजं त्वत्पादौ जननि जयतश्चित्रमिह किम् पदं ते कान्तिना प्रपदमपदं देवि विपदां कथं तेन साधिः कठिनकमटीखर्परतुलां कथं बाहस्ताभ्याम् उपयमनकाले पुरभिदा यदा रायणस्त्वं दृशति दयमानेन मनसा नखेर्नार्कस्त्रीणां करकमलसङ्कोचशशिभिः तरुणां दिव्यानां असतैव ते चण्डिचरणौ फलानि स्वस्तेभ्यः किसलयकराग्रेण ददतां दरिद्रेभ्यो भद्रा श्रियमनिशमर्हाय ददतो। कदा। कथय कलितालक्तकरसं पिबेयं विद्यार्थी तव चरणनिर्णेजनजलं प्रकृत्या मूकानामपि च कविता कारणतया यदा धत्ते वाणी मुखकमलताम्बूलरसतां पदन्यासक्रीडा परिचयमिवाराद्धुमनसा चरन्तस्ते खेलं भवनकलहंसा न जहति स्ववीक्षेषे शिक्षा सुभगमणिमञ्जीररणिता छलादाचख्यानं चरणकमलं चारुचरिते गतास्ते त्वं द्रोहिण हरिरुद्रेश्वरभृता शिवा स्वच्छाया झटितकपटप्रच्छदपटा त्वदीयानां भासा प्रतिफलनरागारुणदया शरीरे शृङ्गारो रसैव दृशं बोधिकुतुकम् अराळाकेशेषु प्रकृतिसरलामन्दहसिते श्रीशाभ्याचिते द्विषदिव कठोरा कुचतटे वृषं तन्वी मध्ये पृथुरपि वरारोह विषये जगत्रातु शम्भो जयति करुणाकाशितरुणा समानीतपद्भ्यां मणिमुकुरतामम्बरमणि तया दास्यादन्तः स्थिमितकिरणश्रेणिमसृणां ददाति त्वद्वक्त्र प्रतिफलनमश्रान्तविकचं निरातङ्कं चन्द्रा निजहृदयपङ्केरुहमिव अलङ्ककस्तूरी रजनिकरबिम्बां जलमयं कलाभिः कर्पूरे मरकतकरण्डं निवेदितम् अतस्त्वद्भोगेन प्रतिदिनमिदं रिक्तकुहरं विधिर्भूयो भूयो निविडयति नूनं तव कृते पुरारातेरस्तः पुरमसि ततस्त्वच्चरणयो सपर्या मर्यादा सरलकरणानामसुलभा तथाप्येते वीता शतमकमुखा सिद्धिमतुलां तव द्वारोपान्त स्थितिभिरणिमाद्याभिरमरा फलत्रं वेदान्तं कति कति भजन्ते न कवया श्रियो देव्या को वा न भवति पतिकैरपि धने महादेवं हित्वा तव सति सती नाम चरणे। कुचाभ्यामासङ्गः पुरमकदरोराप्यसुलभा स्वदेहोद्भूताभिर्भिरधिरणिमाद्याभिरभितो निषेव्यामि त्वाम् अहमिति सदा भावयति या किमाश्चर्यं तस्य त्रिनयन समृद्धि प्रणयता महासम्मतानि विरचयति नीराजन विधिं गिरामाहुर्देवीं द्रुहिण गृहिणीमागमविदो हरे पत्नीं पद्मां हरसहचरीमादृतनयां तुरीया कापि त्वं दुरधिगमनी सैव महिमा महामाया विश्वं भ्रमयसि परब्रह्ममहिषी समुद्भूतस्थूला स्तनभरमुरश्चारुहसितं कटाक्षे कन्दर्पा कतिचन कदम्ब धृतिवपु हरस्य स्वभ्रान्ति मनसि जनयन्ति स्वविमला भयता ये भक्ता चरिणति नवीशामियमुमे सरस्वत्या लक्ष्म्या विधिहरिसपत्नो विहरते रते पातिव्रत्या शिथिलयति रम्येण वपुषा चिरं जीवन्नेव शपितपशुपाशौ यदिकरा परब्रह्माभिखं रसयति रसं त्वद्भजनवान् निधेनित्यस्मेरे निरवधि गुणे नीति निगुणे निराघात ज्ञाने नियम परचित्ते कविलये नियत्या निरुक्ते निखिल निगमान्तस्तुतपदे निरातङ्के नित्ये निमभयममापि स्तुतिमिमां प्रदिमात्रा दिवसकरनीराजनविधि सुधासुतश्चन्द्रो फलजललभैर्यरचना स्वकीयैरम्भोभिः सलिलनिधिसौहित्यकरणं त्वदीयाभिर्वाग्भिः तव जननि वाचा स्तुतिर्या नयाणानेवानां त्रिगुणजनितानामपि शिरे तवे पूजा पूजा तव चरणयो या विरचिता पादो गहनमणिपीठास्य निकटे स्थिता एते शश्वं मुकुलितकरोत्तं समुकुटा। आखिरी श्लोक। नमस्ते नमस्ते विभो विश्वमूर्ते नमस्ते नमस्ते चिदानन्दमूर्ते। नमस्ते नमस्ते तपोयोगगम्यं नमस्ते नमस्ते श्रुतिज्ञानगम्यं नमस्ते नमस्ते विभो विश्वमूर्ते नमस्ते नमस्ते चिदानंदमूर्ते। आंखों को बंद करके कुछ क्षणों के लिए शांत बैठे रहें और हमारे बाद में शांति मंत्रों को दोहराइएगा। असतो मा सद्गमय असतो मा सद्गमय तमसो मा ज्योतिर्गमय तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतं गमय मृत्योर्मा अमृतं गमय सर्वेषां स्वस्तिर्भवतु सर्वेषां स्वस्तिर्भवतु सर्वेषां शान्तिर्भवतु सर्वेषां शान्तिर्भवतु सर्वेषां पूर्णं भवतु सर्वेषां पूर्णं भवतु सर्वेषां मङ्गलं भवतु सर्वेषां मङ्गलं भवतु। लोकाः समस्ता सुखिनो भवन्तु सुखिनो भवन्तु। ॐ त्र्यम्बकं यजामहे ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् उर्वारुकमिव बन्धनात् मृत्योर्मुक्षीयमामृतात् मृत्योर्मुक्षीयमामृतात्। ॐ शान्ति शान्ति शान्तिः। ॐ शान्ति शान्ति शान्तिः। हरिः ओम हरिः ओम। हरि ओम तत्सत् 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 हरि ओम तत्सत्। धीरे से आंखों को खोल लीजिए। हरि ओम।